श्रीहरिः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं ॐ श्री परमात्मने नमः। अष्टादशश्लोकी गीता अर्जुन उवाच निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि मत्वा शरणमाहवे श्री भगवानुवाच योगस्थः गुरुकर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते श्रद्धावल्लभते ज्ञानम् तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्ति मचिरेणाधिगच्छति मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः दैविः सा गुणमयी मम माया दुरत्यया मामिव ये प्रपद्यन्ते मायामेतां तरन्ति ते अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मादिदो जनः अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः
यो मामजमुनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापहि प्रमुच्यते मत्कर्म कृन्मत्कर्मो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः समानेति भगवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानकर्मफलत्याग त्यागच्छन्तेरनन्तरम् यद्रव्यं चापि विद्धि सर्वक्षेत्रेषु भारत यत्र क्षेत्रजज्ञानम् जतज्ञानं मतं मम अन्तर्जुभ्यविचारेण भक्तियोगेन सेवते सगुणं समतीतैतान् ब्रह्मभूयाय कल्पते निर्माणमोहा इतसङ्गदोष अध्यात्मनित्या विनिवृत्तकामः बन्धैर्विमुक्तः सुखदुःखसंज्ञे गच्छन्त्यमूढः पदमं व्ययन्तात् यः शस्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् मनः प्रसादसंयमम् मौनमत्पादिनिग्रहः भावसंशुद्धिर्विधेयेत तपोमानसमुच्यते सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः गीतामहात्म्य गीतासारमिदं पुण्यम् यः पठेत्सु समाहितः विष्णुलोकमवाप्नोति वयशोकविनाशनम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टादशश्लोकी गीता ॐ श्रीकृष्णार्पणमस्तु योगे संसच्चिदानन्दम्
वासुदेवं रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं वासुदेवं कथाभूतं श्रवणे च महापुण्यं मनने पावनाशनं पठने मुक्तिदायकं गुरु कृष्णचंद्र भगवान की राधा मैया की आनंद गंध सचिदानंद परमानंद भगवान की गुरु गोविंद राधे राधे।